श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुंदरकांडे षट्षष्टितमः सर्गः। एवमुक्तो हनुमता रामो दशरथात्मजः तं मणिं हृदये कृत्वा प्ररुरोदसलक्ष्मणः। तन्तु दृष्ट्वा मणिश्रेष्ठं राघवः शोककर्षितः नेत्राभ्यामश्रुपूर्णाभ्यां सुग्रीवमिदमब्रवीत्। यथैव धेनुश्रवति स्नेहाद्वत्सस्य वत्सला तथा ममापि हृदयं मणिरत्नस्य दर्शनात्। मणिरत्नमिदं दत्तं वैदेह्याः श्वशुरेण मे वधूकाले यथा बद्धं अधिकं मूर्ध्नि शोभते। अयं हि जलसम्भूतः मणिः सज्जनपूजितः यज्ञे परमतुष्टेन दत्तः शक्रेण धीमता। इमं दृष्ट्वा मणिश्रेष्ठं यथा तातस्य दर्शनं अद्यास्म्यवगतः सौम्य वैदेहस्य तथा विभोः। अयं हि शोभते तस्याः प्रियाया मूर्ध्नि मे मणिः। अस्याद्य दर्शनेनाहं प्राप्तां तामिव चिन्तये। किमाह सीता वैदेही ब्रूहि सौम्य पुनः पुनः पिपासुमिव तो येन सिञ्चन्ति वाक्यवारिणा। इतस्तु किं दुःखतरं यदिमं वारिसंभवं मणिं पश्यामि सौमित्रे वैदेहीमागतां विना। चिरं जीवति वैदेही यदि मासं धरिष्यति क्षणं सौम्य न जीवेयं विना तामसिते क्षणां। नयमामपि तं देशं यत्र दृष्टा मम प्रिया न तिष्ठेयं क्षणमपि प्रवृत्तिमुपलभ्य च। कथं सा मम शुश्रोणी भीरुभीरुः सती सदा भयावहानां घोराणां मध्ये तिष्ठति रक्षसाम्। शारदस्तिमिरोन्मुक्तः नूनं चन्द्रैवाम्बुदैः आवृतं वदनं तस्याः न विराजति राक्षसैः। किमाह सीता हनुमन् तत्त्वतः कथयाद्य मे एतेन खलु जीविष्ये भेषजेनातुरो यथा। मधुरा मधुरालापा किमाह मम भामिनी मद्विहीना वरारोहा हनुमन् कथयस्व मे। दुःखात् दुःखतरं प्राप्य कथं जीवति जानकी। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुंदरकांडे षट्षष्टितमः सर्गः सम्पूर्णः।